श्रीकृष्ण त्वत्पदोपासनमभयसमं बद्धमित्यार्थदृष्टेः मर्त्यसातस्य मन्ये व्यपसरति भयं येन सर्वात्मनैव यत्तावत् त्वत्प्रणीतानिह भजनविधिनास्तितो मोहमार्गे धावन्नप्यावृताक्षः स्खलति न कुहचिद्देव देवाखिलात्मन् भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे त्वय्यसावर्पयामि जात्यापि हश्वपाकस्त्वयि निहितमनः कर्म वागेन्द्रियार्था प्राणो विश्वं पुनीते न तु विमुखमनास्त्वत्पदा विप्रवर्यः। भीतिर्नाम द्वितीयाद्भवति ननु मनः कल्पितं च द्वितीयं तेनैक्याभ्यासशीलो हृदयमिह यथा शक्तिबुद्ध्या निरुन्द्यान् माया विद्येतु तस्मिन् पुनरपि न तथा भाति मायादिनातं तं त्वां भक्त्या महत्या सततमनुभजन्नीशभीतिं विजह्यां भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसां मासाद्ये पुण्यभाजां श्रिय इव जगति श्रीमतां सङ्गमेन तत्सङ्गो देव भूयान् मम खलु सततं तन्मुखादुन्मिषद्भिः त्वन्माहात्म्यप्रकारैर्भवति च सुदृढा भक्तिरुद्धूतपापां श्रेयो मार्गेषु भक्तावधिकभपु मतेर्जन्म कर्माणि भूयो गायन् क्षेमाणि नामान् यपि तदुभयतः प्रधृतं प्रधृतात्मा उद्यद्दासः कदाचित् कुचिदपि रुदन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रलुत्सन्नयि कुरु करुणां लोकबाह्यश्चरेयं भूतानेतानि भूतात्मकमपि सकलं पक्षिमस्यान् मृगादीन् मर्त्यान् मित्राणि शत्रूनपि यमितमति स्मन्मया ज्ञानमानि त्वत्सेवायां हि सिद्ध्येन्मं मम तव कृपया भक्तिदार्ढ्यं विरागः त्वत्तत्त्वस्यावबोधोऽपि च भुवनपते यत्नभेदं विनैवां नो मोह्यन् क्षुत्रुडादैर्भवसरणिभवैत्वन्निलीनाशयत्वात् चिन्ता सात्यच्छाशालीं निमिषिलवमपि त्वत्पदाकं प्रकम्पनः त्वत्पदादप्रकम्पनः इष्टानिष्टेषु तुष्टि व्यसनविरहितो मायिकत्वावबोधा ज्योत्साभिस्वन्नखेन्दोरधिक शिशिरितेनात्मना सञ्चरेयन् भूतेष्वेषु त्वदैक्यस्मृति समधिगतो नाधिकारोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमतिषु कृपादिट्सु भूयादुपेक्षाम् आचार्यां वा समर्चा कुतुकमुरुतरश्रद्धया वर्धतां मे त्वत्संसेवी तथापि द्रुतमुपलभते भक्तलोकोत्तमत्वम् आवृत्य त्वत्स्वरूपं क्षितिजलमरुदाद्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मावली विवशगतिं दुःखजाले क्षिपन्ति त्वन्मायामाविभूर्मां मयि भुवनपते कल्पते तत्प्रशान्त्यै त्वत्पादे भक्तिरेव यदवददै विभो सिद्धयोगी प्रबुद्धः। दुःखान्यालोक्य जन्तुष्वलमुदितविवेको हमाचार्यवर्या लब्ध्वा त्वद्रूपतत्त्वं गुणचरितकथाद्युद्भवद्भक्तिभूमा मायामेनां तरित्वा परमसुखमये त्वत्पदे मोदिता हे तस्यायं पूर्वरङ्गः पवनपुरपते नाशयाशेषरोगान् तस्यायं पूर्वरङ्गः पवनपुरपते नाशयाशेषरोगान्।